अमोघशिवकवचं विनियोगः। अस्य श्रीशिवकवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, श्रीसदाशिवरुद्रो देवता, ह्रीं शक्तिः, वं कीलकं, श्रीं ह्रीं क्लीं बीजं, सदाशिवप्रीत्यर्थे शिवकवचस्तोत्रजपे विनियोगः। ऋष्यादिन्यासः। ॐ ब्रह्मर्षये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्रीसदाशिवरुद्रदेवतायै नमः हृदि, ह्रीं शक्तये नमः पादयोः, वं कीलकाय नमः नाभौ, श्रीं ह्रीं क्लीमिति बीजाय नमः गुह्ये, विनियोगाय नमः सर्वाङ्गे। अथ करन्यासः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ ह्रीं रां सर्वशक्तिधाम्ने ईशानात्मने अङ्गुष्ठाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ नं ह्रीं नित्यतृप्तिधाम्ने तत्पुरुषात्मने तर्जनीभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ मं रूं अनादिशक्तिधाम्ने अघोरात्मने मध्यमाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ सिं ह्रैं स्वतन्त्रशक्तिधाम्ने वामदेवात्मने अनामिकाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ वां रौं अलुप्तशक्तिधाम्ने सद्योजातात्मने कनिष्ठिकाभ्यां नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ यं रः अनादिशक्तिधाम्ने सर्वात्मने करतलकरपृष्ठाभ्यां नमः। हृदयादि अङ्गन्यासः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ ह्रीं रां सर्वशक्तिधाम्ने ईशानात्मने हृदयाय नमः। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ नं ह्रीं नित्यतृप्तिधाम्ने तत्पुरुषात्मने शिरसे स्वाहा। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ मं रूं अनादिशक्तिधाम्ने अघोरात्मने शिखायै वषट्। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ सिं ह्रैं स्वतन्त्रशक्तिधाम्ने वामदेवात्मने कवचाय हुं। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ वां रौं अलुप्तशक्तिधाम्ने सद्योजातात्मने नेत्रत्रयाय वौषट्। ॐ नमो भगवते ज्वलज्वालामालिने, ॐ यं रः अनादिशक्तिधाम्ने सर्वात्मने अस्त्राय फट्। अथ ध्यानम्। वज्रदंष्ट्रं त्रिनयनं कालकण्ठमरिन्दमं सहस्रकरमप्युग्रं वन्दे शम्भुम् उमापतिम्। ऋषभ उवाच। अथापरं सर्वपुराणगुह्यं निहसे सपापौघहरं पवित्रं जयप्रदं सर्वविपद्विमोचनं वक्ष्यामि शैवं कवचं हिताय ते। नमस्कृत्य महादेवं विश्वव्यापिनमीश्वरं वक्ष्ये शिवमयं वर्म सर्वरक्षाकरं नृणां। शुचौ देशे समासीनो यथावत्कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम्। हृत्पुण्डरीकान्तरसन्निविष्टं स्वतेजसा व्याप्तनभोवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत्परानन्दमयं महेशम्। ध्यानावधूताखिलकर्मबन्धश्चिरं चिदानन्दनिमग्नचेताः षडक्षरन्याससमाहितात्मा शैवेन कुर्यात् कवचेन रक्षाम्। मां पातु देवोऽखिलदेवतात्मा संसारकूपे पतितं गभीरे तन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थम्। सर्वत्र मां रक्षतु विश्वमूर्तिर्ज्योतिर्मयानन्दघनश्चिदात्मा अणोरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात्। यो भूस्वरूपेण बिभर्ति विश्वं पायात् स भूमेर्गिरिशोऽष्टमूर्तिः। योपां स्वरूपेण निर्णां करोति सञ्जीवनं सोऽवतु मां जलेभ्यः। कल्पावसाने भुवनानि दग्ध्वा सर्वाणि यो नृत्यति भूरिलीलः। सकालरुद्रोऽवतु मां दवाग्निर्वात्यादिभीतेरखिलाच्च तापात्। प्रदीप्तविद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः। चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्रम्। कुठारवेदाङ्कुशपाशशूलकपालढक्काक्षगुणान् दधानः। चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायादघोरो दिशि दक्षिणस्याम्। कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः। त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योऽधिजातो वतु मां प्रतीच्याम्। वराक्षमालाभयटङ्कहस्तः सरोजकिञ्जल्कसमानवर्णः। त्रिलोचनश्चारुचतुर्मुखो मां पायादुदीच्यां दिशि वामदेवः। वेदाभ्येष्टाङ्कुशपाशटङ्ककपालढक्काक्षकशूलपाणिः। सितद्युतिः पञ्चमुखो वतान्मा आमीशान ऊर्ध्वं परमप्रकाशः। मूर्धान्नमव्यान्मम चन्द्रमौलिर्भालं ममाव्यादथ भालनेत्रः। नेत्रे ममाव्याद्भगनेत्रहारी नाशां सदा रक्षतु विश्वनाथः। पायाच्छ्रुति मे श्रुतिगीतकीर्तिः कपोलमव्यात् सततं कपाली। वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः। कण्ठं गिरीशोऽवतु नीलकण्ठः पाणिद्वयं पातु पिनाकपाणिः। दोर्मूलमव्यान्मम धर्मबाहुर्वक्षस्थलं दक्षमखान्तको व्यात्। ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी। हेरम्बतातो मम पातु नाभिं पायात् कटिं धूर्जटरीश्वरो मे। ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरो व्यात्। जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात्तुरवन्द्यपादः। महेश्वरः पातु दिनादियामे मां मध्ययामेवतु वामदेवः। त्र्यम्बकः पातु तृतीययामे वृषध्वजः पातु दिनान्त्ययामे। पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे। गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम्। अन्तः स्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिः स्थितं माम्। तदन्तरे पातु पतिः पशूनां सदा शिवो रक्षतु मां समन्तात्। तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः। वेदान्तवेद्योऽवतु मां निषण्डं मामव्ययः पातु शिवः शयानम्। मार्गेषु मां रक्षतु नीलकण्ठः शैलादिदुर्गेषु पुरत्रयारिः। अरण्यवासादिमहाप्रवासे पायान्मृगव्याध उदारशक्तिः। कल्पान्तकाटोपपटुप्रकोपः स्फुटाट्टहासोच्चलिताण्डकोशः। घोरारिसेनार्णवदुर्निवार महाभयाद्रक्षतु वीरभद्रः। पत्यस्वमातङ्गघटावरूथ सहस्रलक्षायुतकोटिभीषणम्। अक्षौहिणीनां शतमाततायिनां छिन्द्यान्मृडो घोरकुठारधारया। निहन्तु दस्यून् प्रलयानलार्चिर्ज्वलत्रिशूलं त्रिपुरान्तकस्य। शार्दूलसिंहर्षवृकादिहिंस्रान् सन्त्रासयत्वेषधनुः पिनाकम्। दुःस्वप्नदुःशकुनदुर्गतिदौर्मनस्य दुर्भिक्षदुर्व्यसनदुःसह दुर्यसांसि। उत्पाततापविषभीतिमसद्ग्रहार्ति व्याधिश्च नाशयतु मे जगतामधीशः। ॐ नमो भगवते सदाशिवाय सकलतत्त्वात्मकाय सकलतत्त्वविहाराय सकललोकैककर्त्रे सकललोकैकभर्त्रे सकललोकैकहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवरप्रदाय सकलदुरितार्तिभञ्जनाय सकलजगदभयङ्कराय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजाभाषाय निर्गुणाय निरुपमाय निरूपाय निराभाषाय निरामयाय निष्प्रपञ्चाय निष्कलङ्काय निर्द्वन्द्वाय निस्सङ्गाय निर्मलाय निर्गमाय नित्यरूपविभवाय निरुपमविभवाय निराधाराय नित्यशुद्धबुद्धपरिपूर्ण सच्चिदानन्दाद्वयाय परमशान्तप्रकाशतेजोरूपाय जय जय महारुद्र महारौद्र भद्रावतार दुःखदावदारण। महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वांग खड्ग चर्म पाशांकुश डमरू शूल चाप बाण गदा शक्ति भिन्दिपाल तोमर मुसल मुद्गर पट्टिस परशु परिघ भुसुंडी शतघ्नि चक्राद्य आयुध भीषणकर सहस्रमुख दंष्ट्राकराल विकटाट्टहास विस्फारित ब्रह्मांड मंडल नागेन्द्र कुंडल नागेन्द्रहार नागेन्द्र बलय नागेन्द्र चर्मधर मृत्युंजय त्र्यंबक त्रिपुरांतक विरूपाक्ष विश्वेश्वर विश्वरूप वृषभवाहन विषभूषण विश्वतोमुख सर्वतो रक्ष रक्ष मां ज्वल ज्वल महामृत्युभयमपमृत्युभयं नाशय नाशय रोगभयम् उत्सादयोत्सादय विषसर्पभयं शमय शमय चोरभयं मारय मारय मम शत्रून् उच्चाटयोच्चाटय शूलेन विदारय विदारय कुठारेण भिन्दि भिन्दि खड्गेन छिन्दि छिन्दि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कूष्माण्ड वेताल मारीगण ब्रह्मराक्षसान् सन्त्रासय सन्त्रासय मामभयं कुरु कुरु वित्रस्तं माम आश्वासय आश्वासय नरकभयान् मामुद्धारय उद्धारय सञ्जीवय सञ्जीवय क्षुत्रिभ्यां माम आप्यायय आप्यायय दुःखातुरं माम आनन्दय आनन्दय शिवकवचेन माम् आच्छादय आच्छादय त्र्यम्बकं सदाशिव नमस्ते नमस्ते नमस्ते। ऋषभुवाच इत्येतत् कवचं शैवं वरदं व्याहृतं मया सर्वबाधाप्रशमनं रहस्यं सर्वदेहिनां यः सदा धारयेन्मर्त्यः शैवं कवचमुत्तमं न तस्य जायते क्वापि भयं शम्भोरनुग्रहात् क्षीणायुर्मृत्युमापन्नो महारोगहतोऽपि वा सद्यः सुखमवाप्नोति दीर्घमायुश्च विन्दति सर्वदारिद्र्यशमनं सौमङ्गल्यविवर्धनं यो धत्ते कवचं शैवं स देवैरपि पूज्यते महापातकसङ्घातैर्मुच्यते चोपपातकैः देहान्ते शिवमाप्नोति शिववर्मानुभावतः। त्वमपि श्रद्धया वत्स शैवं कवचमुत्तमं धारयस्व मया दत्तं सद्यः श्रेयो ह्यवाप्स्यसि। सूत उवाच इत्युक्त्वा ऋषभो योगी तस्मै पार्थिवसूनवे ददौ शङ्खं महारावं खड्गं चारिनिषूदनं पुनश्च भस्म सम्मन्त्र्य तदङ्गं सर्वतो स्पृशत् गजानां षट्सहस्रस्य द्विगुणं च बलं ददौ भस्मप्रभावात् सम्प्राप्य बलैश्वर्यधृतिस्मृतिः स राजपुत्रः सुशुभे सदर्क इव श्रिया तमाह प्राञ्जलिं भूयः स योगी राजनन्दनम् एष खड्गो मया दत्तस्तपो मन्त्रानुभावतः सितधारमिमं खड्गं यस्मै दर्शयसि स्फुटं स सद्यो म्रियते शत्रुः साक्षान् मृत्युरपि स्वयम् अस्य शङ्खस्य निर्ह्रादं ये शृण्वन्ति तवाहिताः ते मूर्छिताः पतिष्यन्ति न्यस्तशस्त्राविचेतना खड्गशङ्खाविमौ दिव्यौ परसैन्यविनाशिनौ आत्मसैन्यस्वपक्षाणां शौर्यतेजो विविर्धनौ एतयोश्च प्रभावेन शैवेन कवचेन च द्विषट्सहस्रनागानां बलेन महतापि च भस्मधारणसामर्थ्याच्छत्रुसैन्यं विजेष्यसि प्राप्य सिंहासनं पैत्र्यं गोप्तासि पृथिवीमिमाम् इति भद्रायुषं सम्यगनुशास्य समात्रिकं ताभ्यां सम्पूजितः सोऽथ योगी स्वैरगतिर्ययौ। रुद्रमृत्युञ्जयस्तोत्रम्। आनन्दभैरव उवाच श्रुतं च साधनं पुण्यं महारुद्रस्य सुन्दरी मणिपूरे प्रकाशं च कथितं ज्ञाननिर्णयम् अकस्मात् सिद्धिसम्पत्तिं नुतिं वद महाप्रियां यस्य श्रवणमात्रेण पाठेन योगनिवसम्। श्री आनन्दभैरवी उवाच। परमानन्ददेवेश योगानामधिपप्रभो। स्तोत्रं रुद्रस्य वक्ष्यामि सारात् सारं परात्परम्। यज्ज्ञात्वा योगिनः सर्वे षट्चक्रपरिभेदकाः। आकाशगामिनः सर्वे स्वर्गमोक्षाभिलाषुकाः। महादेवसमाः सर्वे देवाश्च स्वर्गभोगिनः। सर्वरक्षाकरं स्तोत्रं ये पठन्ति निरन्तरं ते यान्ति ब्रह्मसदनं सिद्धमुख्या महीतले। ॐ भजामि शम्भुं सुखमोक्षहेतुं रुद्रं महाशक्तिसमाकुलाङ्गं रौद्रात्मकं चारुहिमांशुशेखरं कालं गणेशं सुमुखाय शङ्करं मृत्युञ्जयं जीवनरक्षकं परं शिवं परब्रह्मशरीरमङ्गलम्। हिमांशुकोटिक्षविमादधानं भजामि पद्मद्वयमध्यसंस्थितं सर्वात्मकं कामविनाशमूलं तं चन्द्रचूडं मणिपूरवासिनं। चतुर्भुजं ज्ञानसमुद्रयाढ्यं पाशं मृगाक्षं गुणसूत्रव्याप्तं धरामयं तेजसमिन्दुकोटिं वायुं जलेशं गगनात्मकं परं। भजामि रुद्रं कुललाकिनीगतं सर्वाङ्गयोगं जयदं सुरेश्वरं। शुक्रं महाभीमनयं पुराणं प्राणात्मकं व्याधिविनाशमूलं यज्ञात्मकं कामनिवारणं गुरुं। भजामि विश्वेश्वरशङ्करं शिवं वेदागमानामतिमूलदेशं तदद्भवं भद्रहितं परापरं कालान्तकं ब्रह्मसनातनप्रियं। भजामि शम्भुं गगनादिरूढं शिवागमं शब्दमयं विभाकरं भास्वत्प्रचण्डानलविग्रहं ग्रहं ग्रहस्थितं ज्ञानकरं करालं। भजामि शम्भुं प्रकृतीश्वरं हरं छायाकरं योगकरं सुखेन्द्रं मत्तं महामत्तकुलोत्सवाढ्यं योगेश्वरं योगकलानिधिं विधिं विधानवक्तारमहं भजामि। हेमाचलालङ्कृतशुद्धवेषं वराभयादाननिदानमूलं भजामि कान्तं वनमालशोभितं चामूलपद्मामलमालिनं कुलं स्वयं पुराणं पुरुषेश्वरं गुरुं मिथ्याभयाह्लादविभाविनं भजे। भावप्रियं प्रेमकलाधरं शिवं गिरीश्वरं चारुपदारविन्दं ध्यानप्रियं ज्ञानगभीरयोगं भाग्यास्पदं भाग्यसमं सुलक्षणं शूलायुधं शूलविभूषिताङ्गं श्रीशङ्करं मोक्षफलक्रियं भजे। नमो नमो रुद्रगणेभ्य एव मृत्युञ्जयेभ्यः कुलचञ्चलेभ्यः शक्तिप्रियेभ्यो विजयादिभूतये शिवाय धन्याय नमो नमस्ते। बाह्यं त्रिशूलं वरसूक्ष्मभावं विशालनेत्रं तनुमध्यगामिनं महाविपद्दुःखविनाशबीजं प्रज्ञादयाकान्तिकरं भजामि। पुरान्तकं पूर्णशरीरिणं गुरुं स्मरारिमाद्यं निजतर्कमार्गम् अनादिदेवं दिविदोषघातिनं भजामि पञ्चाक्षरपुण्यसाधनं दिगम्बरं पद्ममुखं करस्थं स्थितिक्रियायोगनियोजनं भवं भवात्मकं भद्रशरीरिणं शिवं भजामि पञ्चाननमर्कवर्णं। मायामयं पङ्कजदामकोमलं दिग्व्यापिनं दण्डधरं हरेश्वरं त्रिपक्षकं त्र्यक्षरबीजभावं त्रिपद्ममूलं त्रिगुणं भजामि। विद्याधरं वेदविधानकार्यं काव्यागतं नीतनिनादतोषं नित्यं चतुर्वर्गफलादिमूलं वेदादिसूत्रं प्रणमामि योगं। वेदान्तवेद्यं कुलशास्त्रविज्ञं क्रियामयं योगस्वधर्मदानं भक्तेश्वरं भक्तिपरायणं वरं भक्तं महाबुद्धिकरं भजाम्यहं। गतागतं गम्यमगम्यभावं समुल्लसत्कोटिकलावतंसं भावात्मकं भावमयं सुखासुखं भजामि भर्गं प्रथमारुणप्रभं बिन्दुस्वरूपं परिवादवादिनं मध्याह्नसूर्यायुतसन्निभं नवं विभूतिदानं निजदानदानं दानात्मकं तं प्रणमामि देवं। कुम्भापहं शत्रुनिकुम्भघातिनं दैत्यारिमीशं कुलकामिनीशं प्रीत्यान्वितं चिन्त्यमचिन्त्यभावं प्रभाकराह्लादमहं भजामि। त्रिमूर्तिमूलाय जयाय सम्भवे हिताय लोकस्य वपुर्धराय नमो भयाञ्छिन्नविघातिने पते नमो नमो विश्वशरीरधारिणे तपः फलाय प्रकृतिग्रहाय गुणात्मने सिद्धिकराय योगिने नमः प्रसिद्धाय दयातुराय वाञ्छाफलोत्साहविवर्धनाय ते। शिवममरमहान्तं पूर्णयोगाश्रयन्तं धरणिधरकराब्जैर्वर्धमानं त्रिसर्गं विषममरणघातं मृत्युपूज्यं जनेशं विधिगणपतिसेव्यं पूजये भावयामि। एतत् स्तोत्रं पठेद् विद्वान् मुनिर्योगपरायणः नित्यं जगन्नाथगुरुं भावयित्वा पुनः पुनः। मणिपूरे वायुनिष्ठो नित्यं स्तोत्रं पठेद्यदि जीवन्मुक्तश्च देहान्ते परं निर्वाणमाप्नुयात्। अघोरमूर्तिकवचम्। ॐ श्री गणेशाय नमः। ॐ श्री अघोरभैरवाय नमः। भैरवी उवाच। भगवन् करुणाम्भोधे शास्त्राम्भोनिधिपारग पुरास्माकं वरो दत्तः तं दातुं मे क्षमो भव। भैरव उवाच। सत्यं पुरा वरो दत्तो वरं वरय पार्वती। यत्किञ्चिन् मनसीष्टं स्यात् तद्दातुं ते क्षमोऽस्म्यहं। देवी उवाच। अघोरस्य महादेव कवचं देव दुर्लभं शीघ्रं मे दयया ब्रूहि यद्यहं प्रेयसी तव। भैरव उवाच। अघोरकवचं वक्ष्ये महामन्त्रमयं परं रहस्यं परमं तत्त्वं न चाख्येयं दुरात्मने। अस्य श्री अघोरकवचस्य महाकालभैरव ऋषिः अनुष्टुप् छन्दः श्रीकालाग्निरुद्रो देवता क्ष्मीं बीजं क्ष्मां शक्तिः क्षमः कीलकं श्री अघोरविद्यासिद्ध्यर्थं कवचपाठे विनियोगः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वतः सर्वसर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ अघोरो मे शिवः पातु श्रीमेघोरो ललाटकम्। ह्रीं घोरो मेवतां नेत्रे क्लीं घोरो मेवताच्छति। सौहतरेभ्यो वताङ्गडौक्षीनासां पातु सर्वतः छं। मुखं पातु मे सर्वो अघोरः सर्वो वताङ्गलम्। घोरश्च मे वतात् स्कन्धौ हस्तौ ज्वलन्नमोऽवतु। ज्वलनः पातु मे वक्षः क्वच्छिं प्रज्वलरुद्रकः। पार्श्वौ प्रज्वलरूपेभ्यो नाभिं मे घोररूपभृत्। शिश्नं मे शूलपाणिश्च गुह्यं रुद्रः सदावतु। कटिं मे मृतमूर्तिश्च मेढ्रोऽव्यान्नीलकण्ठकः। ऊरु चन्द्रजटः पातु पातु मे त्रिपुरान्तकः। जङ्घे त्रिलोचनः पातु गुल्फौ याज्ञियरूपवान्। अघोरोऽङ्घ्रि च मे पातु पादौ मे घोरभैरवः। पादादिमूर्धपर्यन्तमघोरात्मा शिवोऽवतु। शिरसः पादपर्यन्तं पायान्मे घोरभैरवः। प्रभाते भैरवः पातु मध्याह्ने वटुकोऽवतु। सन्ध्यायां च महाकालो निशायां कालभैरवः। अर्धरात्रे स्वयं घोरो निशान्ते मृतरूपधृत्। पूर्वे मां पातु ऋग्वेदो यजुर्वेदस्तु दक्षिणे। पश्चिमे सामवेदो व्याद्युत्तरे अथर्ववेदकः। आग्नेयामग्निरव्यान्मां नैऋत्यां नित्यचेतनः। वायव्यां रौद्ररूपो व्यादैशान्यां कालशासनः। ऊर्ध्वो व्याद्ऊर्ध्वरेताश्च पाताले परमेश्वरः। दशदिक्षु सदा पायाद्देवः कालाग्निरुद्रकः। अग्नेर्मां पातु कालाग्निर्वायोर्मां वायुभक्षकः। जलादौर्वामुखः पातु पथि मां शङ्करोऽवतु। निषण्डं योगधेयो व्याद्गच्छन्तं वायुरूपभृत्। गृहे सर्वः सदा पातु बहिः पायादृशध्वजः। सर्वत्र सर्वदा पातु मामघोरोऽथ घोरकः। रणे राजकुले दुर्गे दुर्भिक्षे शत्रुसंसदि। द्यूते मारीभये राष्ट्रे प्रलये वादिनाकुले। अघोरेभ्योऽथ घोरेभ्यो वतान्मां घोरभैरवः। घोरघोरतरेभ्यो मां पायान्मन्मथसङ्गरे। सर्वतः सर्वसर्वेभ्यो भोजनावसरे वतु। नमस्ते रुद्ररूपेभ्यो वतु मां घोरभैरवः। सर्वत्र सर्वदा कालं सर्वाङ्गं सर्वभीतिषु। हं यं रं लं वं शं सं शं हं लं छः अघोरकः। अघोरास्त्राय फट् पातु अघोरो मां सभैरवः। विस्मारितं च यतस्थानं स्थलं यन्नामवर्जितं। तत्सर्वं मामघोरोऽव्यान् मामथाघोरः सभैरवः। भार्यान् पुत्रान् सुहृद्वर्गान् कन्यां यद्वस्तु मामकं। तत्सर्वं पातु मे नित्यम् अघोरो माथघोरकः। स्नाने स्तवे जपे पाठे होमे व्याक्षः अघोरकः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः। सर्वतः सर्वसर्वेभ्यो नमस्तेभ्यो रुद्ररूपेभ्यः। ॐ श्रीं ह्रीं क्लीं सौः क्षमं पातु नित्यं मां श्री अघोरकः। इतीदं कवचं गुह्यं त्रिषु लोकेषु दुर्लभं। मूलमन्त्रमयं दिव्यं त्रैलोक्ये सारमुत्तमम्। अदातव्यमवाच्यञ्च कवचं गुह्यमीश्वरी। अप्रष्टव्यमस्तोतव्यं दीक्षाहीनेन मन्त्रिणा। अदीक्षिताय शिष्याय पुत्राय सरजन्मने। न दातव्यं न श्रोतव्यमित्याज्ञां मामकां शृणु। परं श्रीमहिमानं च शृणु चास्य सुवर्मणः। अदीक्षितो यदा मन्त्री विद्यागृध्नुः पठेदिदं। सदीक्षितम् इति ज्ञेयो मान्त्रिकः साधकोत्तमः। यः पठेन्मनसा तस्य रात्रौ ब्राह्मे मुहूर्तके। पूजाकाले निशीथे च तस्य हस्तेष्टसिद्धयः। दुःस्वप्ने बन्धने धीरे कान्तारे सागरे भये। पठेत् कवच राजेन्द्रं मन्त्री विद्यानिधिं प्रिये। सर्वं तत्प्रशमं याति भयं कवचपाठनात्। रजः सत्त्वतमो रूपमघोरकवचं पठेत्। वाञ्छितं मनसा यद्यत्तत्तत् प्राप्नोति साधकः। कुङ्कुमेन लिखित्वा च भूर्जत्वचिरवौ शिवे। केवलेन सुभक्ष्ये च धारयेन्मूर्ध्नि वा भुजे। यद्यदिष्टं भवेत् तत्तत् साधको लभते चिरात्। यद्गृहे अघोरकवचं वर्तते तस्य मन्दिरे। विद्या कीर्तिर्धनारोग्य लक्ष्मी वृद्धिर्न संशयः। जपेच्चाघोरविद्यां यो विनानेनैव वर्मणा तस्य विद्या जपं हीनं तस्माद्धर्मं सदा पठेत्। अघोरमन्त्रविद्यापि जपन् स्तोत्रं तथा मनुं सद्यः सिद्धिं समायाति अघोरस्य प्रसादतः। इति श्रीदेवदेवेशि अघोरकवचं स्मरेत्। गोप्यं कवचराजेन्द्रं गोपनीयं स्वयोनिवत्।